मङ्गलं पुण्डरीकाक्ष मङ्गलं पुरुषोत्तमः। माधव माधव विष्णु माधवो माधवो हरिः। स्मरन्ते साधवा नित्य सर्वकार्येषु माधवः। धनुर्वत्सा व्रजगता वृषगतजुरगा विवक्षिणा भर्तवह्नि दिव्यस्त्रिपूर्णकुम्भदिजुल्पगणिका पुष्पमाला च पताकां साद्यङ्गमस्यं घृतं वा दधिमधुरजतं काञ्चनं सुफलधान्य मुक्तामाणिक्यलाजा सुखविकनकुला कुर्व। सर्वपाप प्रमुच्यते सर्वक्लेश प्रमुच्यते सर्वदुःख प्रमुच्यते। वटमन्त्रस्य करुणाबिन्दुरुशनुष्टुप्छन्द वटृ महाविष्णु महेश्वर नामधेयस्य देवता वटुग्रहण बीजं ह्रीं श्रीं क्लीं वटुकाय नमः। जायते पुरुषं जमजमनित्यं व्रजामि शरणं हरिशङ्करचक्रगदापाणिकरुणोच्यताम् गोविन्दं रेखाख्यं रक्ष्य मां शरणाङ्गत विष्णुरुष्णुकुरुनिहानि विशिष्टो देवः। नमः। आदित्याजनमग्रेभ्यमावाहयामि अत्रागच्छ हतरतारविन्द्रं अवितारविन्द्रं हवे हवे शुभवसूरविन्द्रं मयामि चक्रं पुरोहितमिन्द्रं स्वस्तिनो ममदतीन्द्रम् इन्द्रादिगोपालभ्यम् इन्द्रादिगोपालभ्यमावाहयामि स्थापयामि पूजयामि निवेदयामि नमो नमः। ॐ गुरुणकुं प्रपनस्मिन् ॐ दत्त्वायामि ब्रह्मणा वन्द्यमान सदा श्रेष्ठयजमानभिर्व्यवडवर्धमानादुरुकुन्भूर्षुवरुणाय नमः। वरुणाय मवाहयामि अत्रागच्छ तद्ग्रामे चतुर्ण्येयस्य भयायां जितेन्द्रिये जदेन सुगृजामरुषु ग्रामदेवते नमः। ग्रामदेवतमवाहयामि अत्रागच्छ यः गच्छ यः तिष्ठत्राधिष्ठनं कुरु यजमानस्य पूजां गृहाणं भूदेवः। ॐ गणपत्यादिपञ्चदेवताभ्यो स्नानं नमः। तन्नो देवीरभीष्टे हतमटकम् सन्निधापतिभद्रासुगङ्गाविनाश्रयं मया स्नातमर्पितस्नानं नमः। सन्ते आसनं नमः, पादासनं नमः, पद्यं नमः, सर्वोत्तरगन्धपुष्पाक्षतम् एतदरम्भाफलेन नैवेद्यं समर्पयामि नमो नमः। कुबेरकुन्दगोविन्द मग्निज्यागरुडध्वजं कुबेरकुन्दगोविन्द मग्निज्यागरुडध्वजं वराहरदक्षिणे पातु नारसिंहस्तु नैऋतं वरण्याङ्गसवं रक्षे रोहिभ्यां कोटकाय नमः। ॐ शङ्खाय नमः। ॐ कुलिकाय नमः। ॐ पद्माय नमः। ॐ महापद्माय नमः। वास्तोस्तपद्यानस्मान् सा विश्वनाम्यो भवान् सकौशिकीं स्वर्गनन्दासृत्वा भृङ्गारे स्नापयन्तु ते हरिदुग्धं कृतंश्चैव मधुकण्डादचैव तां त्वं कण्डोरविद्यं स्वासनन्दात्मनं समर्पयामि नमो नमः। गन्धयो नमः। पुष्पाणि बहुषट् धूपयं दीपयं दर्शयामि द्रुपदिपार्थमल्यार्थकृतम् एतताहम् अक्षरविद्यं समर्पयामि नमो नमः। ॐ भ्रातृभ्यः सन्तुष्टावृभवः। ॐ क्षमा विचित्रा सुतरत्नभूषां तुङ्गाननं पयोधरानतां इन्दे वरं খুঁটো তাড়িয়ে গেলে। ওই জায়গার মারে। তো জায়গায় পারলো সেই জায়গায়। কি খুঁড়ি ওখানে। स्थापने विनियोगः स्वगर्भयन्तप्रचन्दनातिष्ठितिगोत्रं घृताकुलपरावरं पृथिवीमाता वरुणपीत प्राङ्मुखमसद्धोजग्नि समुखे कर्णविनियोग स्वायं नमो नारायणाय वस्तुपुरुषाय ॐ दधिदुग्धं घृतंश्चैव मधु ଅଳ୍ପ ଟିକେ ରଖିଲେ ଆଉ ସବୁ ଢାଳିଦେ। ଦଧିଦୁଗ୍ଧं ଘୃତଂଶ୍ଚୈବ ହଁ ମଧୁଖଣ୍ଡ ତଥୈବ ଚୈତେନ ପଞ୍ଚାମୃତେନ। ସେଟା କାଢ଼ି ଆଣ। ସବୁ ଢାଳିଦେଲ ନା? ନା, ଢାଳିନି। ଆୟୁଷ ସମୟ ତୁ ତେ ବିଶ୍ୱଦଶମ ଭୂର୍ଭୁବସ୍ୱ ସିନ୍ଦୁର। सुवात पुण्यं ऋतस्य धारारुषानवादे कष्टानुभि ऋणुभि पूर्ण्यमानाम् ॐ गन्धद्वारादुरादुस्वाङ् पृष्ट्वाणि गरिष्णीम् ईश्वरी सर्वभूतानां त्वमाहि पितुदिश्रियम् मनोस्तिदृशभूतं गन्धाढ्यासु मनोहरम् अग्रयो देवानां धूपयं प्रतिगृह्यतां ফুলটে মার। ধূপটা বাইরে কেন? আয়ু আয়ু উপরে, হ্যাঁ, ফুলটে পাবো। ॐ শ্রেয়শ্চতুলক্ষ্মীশ্চ পত্ন্যাভরাত্রে পরশুনক্ষত্রাণি রূপমসিন্নব্যাতমিষাণं সর্বলোকমর্মৈষাণায় সর্বলোকমর্মৈষাণায় নমো নমঃ। আণ এটি কাণ पापहं पापकर्माहं भवत्मा भवसम्भवः त्रयिमां पुनरेकाक्षं सर्वपापप्रमुच्यते। पुनस्त्वादित्या रुद्रावसवसमिदतां पुनर्ब्रह्मणो वसुनितज्ञे गुरुतेन त्वं वर्धयस्व। सत्या सन्तु यजमानस्य कामाः। त्वं पुनन्तु मा देवजना पुनन्तु मनसादियं पुनन्तु विश्वकर्मणि जातवेद पुनः हिमाहम्। ॐ भूर्भुवस्व वास्तुपुरुषाय नमः। अनन्दाद्यष्टकलानागभ्यो नमः। पूर्वस्वधराधृतिदिव्यै नमो नमः। ସେଟା ବୁଲି ଆଇବି। ॐ आपदाङ्मपदाङ्तारो दातारो सर्वसम्पदः। मूलदेवताय स्वाहा, मूलदेवताय स्वाहा। सर्वदेवादिभवनसन्तुष्टावरदो भवः। अग्निवृद्धं वन्दे जातवेदहुतासनं सुवर्णवर्णममलं धातारो विशुतुमुखं त्वं ब्रह्मा त्वं विष्णु। विद्यार्थ सिद्ध्यार्थ परितेजोऽसुरार्पि सर्वविघ्नविनाशाय गणाधीप। ମଙ୍ଗଳଂ। ଶ୍ରୀମଦପଙ୍କଜବିଷ୍ଟरो ହରିହର ବାୟୁର ମହେନ୍ଦ୍ର ଚନ୍ଦ୍ର ଭାସ୍କର ବିଟବାଳ। ମୁଣ୍ଡରେ ହଉଛି ତିନିଶୁଳା ମାଟି ଗୋଟେ ଦିନ। ପେଲ ହେ ହଉନି। ଆଉ ଥରେ ପେଲ ଦେ। ଏଥର ହେଲା, ଆଉ ଥରେ ପେଲ ଦେ, ପଳେଇବ। ବାସ୍, ଥାଉ, ହାତରେ ମୁଠେ ଦେବେ। अपराध सहस्राणि क्रियन्ते हनिशं मया दासयमित्वा क्षमस्व परमेश्वर। शान्तिर्भवतु गोत्रस्य नागस्य गोत्रस्य राधिका नामधेयस्य। ଏତ ଗୃହ ଶୁଭାରମ୍ଭ କର୍ମ ଯତ୍କୃତ ତଳେ ପକେଇଦେ। ଭୁଜ ଚାଉଳଟା ଆଣ, ବାସ୍ ବାସ୍।